देवी उवाच देवदेवा महादेवा त्रिकालज्ञानमहेश्वरः करुणाकरदेवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्य श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी सा महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं स्त्रीं बीजफलमित्युक्तं शक्तिस्तु भुवनेश्वरीम् अंगन्यासकरन्यासः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मैः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवळतरां सुखगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीदमह्यं प्रकृतिं विकृतिं नित्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मलयां पद्मां शुचिं स्वाहां स्वदां सुधां धान्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टाविभावरीम् अतिथिं चतिथिं दीप्तां वसुदां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदवसम्भवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकाम् अमृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिराम् इन्दुशितलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां